ब्रह्मलोकादाशेषादालोकालोकपर्वतात् एव सन्ति देवास्तेभ्यो नित्यं नमाम्यहम्। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकृभ्यो चक्षुभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितप्रज्ञानघनप्रत्यगर्थो ब्रह्माहमस्मि सोऽहमस्मि ब्रह्माहमस्मि। श्रीनाथादिगुरुत्रयं गणपतिं वीरभद्रजं भैरवं सिद्धौघं वटुकत्रयं वदयुगं दूतीक्रमं मण्डलं वीराञ्चक्षचतुष्कदक्षिणपकं वीरावलीपञ्चकं श्रीमन्मारणमिन्द्रराजसहितं वन्दे गुरोर्मण्डलं। सहस्रदलपङ्कजे सकलशीतरश्मिप्रभं वराभयकराम्बुजं निफलगन्धपुष्पाम्बरं नवदने क्षिणं सकलदेवतारूपिणं जलजहंसकं ददभिदानपूर्वं गुरुं श्रीदत्तदेवं ह्यवधूतहंसं श्रीरामकृष्णं च सदाशिवेन्द्रं स्वयं प्रकाशाख्यमुनिप्रकाण्डम् अस्मद्गुरों सन्ततमानतोऽस्मि। तमोनान्तानन्दमितीश्वरं नमामि तं मुनिश्रेष्ठं नवधूतमहर्निशं सर्वदेवकृतावासं सर्वलोकनमस्कृतं कृपावतारं लोकेस्याह्यवधूतं समाश्रये। प्रणवानन्दब्रह्मेन्द्रं सुप्रसन्नमकल्मिषं तं नमामि गुरुश्रेष्ठं ज्ञानमार्गप्रदर्शकं श्रीमत्परमहंसपरिव्राजकयोगिवर्य श्रीप्रणवानन्दब्रह्मेन्द्रसरस्वत्यवधूतसद्गुरवे नमो नमः। ओं श्रीभुवनेश्वरी कृपावताराणां नवसारपुरी नवरत्नमणिभूतानां जितेन्द्रियगुणग्रामाणां सततं प्रणवजपनिष्णादानां दीनार्तत्राणबद्धदीक्षाणां मलत्रयपदपाटनलम्पटानाम् अज्ञानध्वान्तविध्वंसविमलकटाक्षवीक्षणविहाराणाम् आत्मज्ञानदानचतुरचरणकमलानां भवजलधिमग्नतरैककृपाविलासानां निरामयनिरञ्जननिर्गुणनिर्विकल्पनिरूपाधिदत्तद्वयकैवल्यान्तसाक्षात्कारपूर्णमानसानां श्रीभुवनेश्वरी स्वरूपाणां श्रीभुवनेश्वरी अवधूतविद्यापीठस्थापकानां श्रीमद् शान्तानन्दब्रह्मेन्द्रसरस्वत्यवधूतपरमहंसपरिव्राजकयोगिवर्य परमगुरूणां तत्करकमलसञ्जातानां साम्प्रतं श्रीभुवनेश्वरी अवधूतविद्यापीठमलङ्कुर्वतां ब्रह्मनिष्ठानां श्रीमद् प्रणवानन्दब्रह्मेन्द्रसरस्वत्यवधूतपरमहंसपरिव्राजकयोगिवर्य सद्गुरूणां पादकमलयोः शिष्यजनैः प्रणामाक्रियन्ते। हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। नगराधिकं दत्तं नगराधिकं तपः नगराधिकं वाच्यं तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ಪರವಾಗಿಲ್ಲ ಸರ್. ಅದೇ ಹೆಂಗೆ ವಿಚಾರ ನಿಮಗೆ ಅದು ಅಲ್ಲಿ ಎದೆಯೇ ಚಾಣಕ್ಯ देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वतजिवावजाजनैः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभिदिष्टमृतन्यतः अधरे सिन्धुशत्रवः इन्द्रयो वृत्रः दृष्टा देवीं वाचुर्नयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सानान्द्रेषु मूर्जन्दुहाना धेनुर्वाग्नां दृष्टदयितो सुमुहूर्तोस्त्युज्जनगृह्णन्तो शुभमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु निध्यात्मान्येन्नमसो वसत्या मित्रं देवं मित्रधेन्नोऽस्तु अनुराधान् हविषाद्धयन्नः शतं जीवेम शरदस्य वीराः दीर्घायुष्यमस्तु आचम्याम्। ह्रीं ह्रीं क्लीं तं शोधयामः। ॐ अक्षतां गृहीत्वा शुक्लां वरधरं विष्णुं चतुर्भुजं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः प्राणानां
ओम ओम नमो वार्ता समस्त तीर्थक्षेत्राला श्री परमेश्वर परमेश्वरी प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव दारावलं तन्त्रबलं तदेव विद्यावलं देवलं तदेव लक्ष्मीपदे हरिं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन प्रथमाप्त्यर्थं माधव महागणपति प्रार्थनापूर्वकं सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विघ्नराजो विनायकः धूमजयत्रगणाध्यक्षपालचन्द्रो गजाननः वक्रतुण्डश्चोर्पकर्णो हैरम्बस्कन्दपूर्वजः कलासङ्ख्यानि नामानि पठे शनिजादिभिः विद्यारम्भे विवाहे च प्रवेशे निर्गमेऽर्थः सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितात्मसिद्ध्यर्थं पूजितो यत्सुरैरपि सर्वविघ्नस्यते तस्मै गणाधिपतये नमः महागणपतये नमः प्रार्थयामि नमस्करोमि अभ्यां शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतरं मन्दरे अष्टाविंशतितमे युगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शताब्देऽस्मिन् वर्तमाने व्यवहारिके प्रभवादित्यसंवत्सराणां मध्ये सौरमानेन स्वस्तिश्री विश्वावसुमनां संवत्सरे उत्तरायणे शिशिरऋतौ मीनमासे कृष्णपक्षे षष्ट्यां शुभदितो वासरः वासरस्तु भौमवासरयुक्तायां ज्येष्ठानक्षत्रयुक्तायां शुभयोगकरणे मंगलसङ्गविशेषेण चित्तायां तस्यां वर्तमानायां षष्ट्यां शुभपुण्यतिथौ पूर्वाषाढानक्षत्रे धनुराशौ आविर्भूतानां प्रणवानन्दब्रह्मेन्द्रसरस्वत्यवधूतसद्गुरुपादानां पादादिशिरोपर्यन्तं समस्तव्याधिदोषविषजोगुणाभिजातदोषनिवारणद्वाराध्यर्थम् दृढगात्रदाय भवद्यप्राप्त्यर्थं वेदोक्तशतायुष्यप्राप्त्यर्थं चिन्तितमनोरथकामना सिद्धिप्राप्त्यर्थम् आसेत हिमाचलपर्यन्तं वासीनां भारतीयानां विदेशीयानां च समस्तभक्तकोटिमहाजनानाम् अन्योन्यतासिद्ध्यर्थं मनक्लेश मनस्सङ्कटनिवारणद्वाराध्यर्थम् आसेत हिमाचलपर्यन्तं वासीनां भारतीयानां भक्तकोटिमहाजनानां कुटुम्बे स्थितानां सर्वे विद्यार्थीनां सकलविद्यापारङ्गतसिद्ध्यर्थं परीक्षायां विशेषप्रथमश्रेण्याम् उत्तीर्णतासिद्ध्यर्थं युवकानां युवतीनां कुलाचारधर्मेण उचितकाले विवाहानुकूल्यतासिद्ध्यर्थम् उचितकाले उद्योगानुकूल्यतासिद्ध्यर्थं व्यापारे दिने दिने धर्ममार्गे लाभ अभिवृद्धिकरणसिद्ध्यर्थं समस्तशापदोषनिवारणद्वारासिद्ध्यर्थं समस्त दृष्टिदोषनिवारणद्वारासिद्ध्यर्थं सर्वभयनिवारणद्वारासिद्ध्यर्थं मध्यपुण्यदिने यथालब्धद्रव्येण वनदुर्गामूलमन्त्रसेत चण्डीहवनाख्यम् आचार्यादिऋत्विग्मुखेन गुरोराज्ञया अद्य करिष्यामः अक्षतान्तरतो निधस्याम्